एकस्मिन् राज्ये कश्चन बुद्धिमान् राजा आसीत्। सः एकवारम् अचिन्तयत्, राज्ये जनाः शान्तेः वास्तविकं स्वरूपं न जानन्ति, अतः तत् ज्ञापनीयम् इति। अतः सः एकां चित्रलेखनस्पर्धाम् आयोजितवान्। तस्यां स्पर्धायां सः घोषितवान् यत् यः कश्चन चित्रकारः शान्तेः वास्तविकस्वरूपप्रतिपादकं चित्रं निर्माति तस्मै बहुमूल्यपुरस्कारः प्रदास्यते इति। तच्छ्रुत्वा राज्ये सर्वे चित्रकाराः आहा महामिकया भागं गृहीत्वा केचन सुन्दरनदीनां, केचन उन्नतपर्वतानां, केचन विहङ्गानां मनोहराणि सुन्दरचित्राणि निर्मितवन्तः। तानि सर्वाणि राजा अत्यन्तं सूक्ष्मदृष्ट्या परिशीलितवान्, परन्तु एकमपि चित्रं रुचिकरं नासीत्। एकमपि चित्रं शान्तेः वास्तविकस्वरूपप्रतिपादकं नास्ति इति सः चिन्तितवान्। अन्ततो गत्वा एकः चित्रकारः एकं विलक्षणं चित्रम् आनीय राज्ञे दत्तवान्। राजा तत् चित्रं स्वीकृत्य अत्यन्तं सूक्ष्मेक्षिकतया तत् परिशील्य सद्यः तम् आहूय बहुमूल्यपुरस्कारं तस्मै दत्तवान्। तस्मिन् चित्रे किमस्ति? दावाग्निना दह्यमानम् एकम् अरण्यं, तस्मिन् अरण्ये एकः महान् वृक्षः, तस्मिन् वृक्षे एकः पक्षिविशेषः उपविश्य अत्यन्तम् आनन्देन कूजति स्म। तद्दृष्ट्वा एतदेव चित्रं शान्तेः वास्तविकस्वरूपप्रतिपादकम् इति चिन्तितवान् राजा। अर्थात् अस्माकं जीवने परिस्थितयः सर्वदा अनुकूलाः एव न भवन्ति। जनाः सर्वदा अनुकूलाः एव न भवन्ति। कदाचित् उपद्रवाः भवन्ति, कदाचित् प्रतिकूलपरिस्थितयः भवन्ति, कदाचित् जनाः प्रतिकूलाः भवन्ति। यदा सर्वाः परिस्थितयः अनुकूलाः एव भवन्ति तदानीमेव अहं शान्तिम् आप्नोमि इति वयं चिन्तयामः, तर्हि अस्माकं जीवने कदापि शान्तिं प्राप्तुं न शक्नुमः। शान्तिः बाह्यपरिस्थितीनाम्